तान्तु वो जलदश्यामाः सार्ङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। तटे शैत्यपावनत्वादिरूपः धर्मः यः प्रयोजनं वर्तते स धर्मः अभिधायाः विषयः नास्ति, लक्षणायाः विषयश्च नास्ति। अतः शब्दे शैत्यपावनत्वादिरूपप्रयोजनोपस्थापनाय कश्चन अन्यः व्यापारः कल्पनीयः। स व्यापारः व्यञ्जना कथ्यते। तटादौ ये शैत्यपावनत्वादयः प्रतीयन्ते तत्र गंगा शब्दस्य संकेतः नास्ति। अतः गंगा शब्दः अभिधया शैत्यपावनत्वादिरूपम् अर्थं बोधयितुं न प्रभवति। एवं लक्षणापि शैत्यपावनत्वादिरूपम् अर्थम् उपस्थापयितुं समर्था नास्ति। तत्र कारणं लक्षणायाः कारणस्य अभावः वर्तते। लक्ष्यार्थः तटः मुख्यार्थः नास्ति। तत्र घोषाधिकरणत्वस्य बाधोऽपि नास्ति। एवं शैत्यपावनत्वादिरूपस्य अर्थस्य कथंचित् मुख्यार्थत्वेन अभिमतेन लक्ष्येन तटेन सह संबंधोऽपि नास्ति। एवं शैत्यपावनत्वादिरूपे धर्मे लक्ष्यत्वेन स्वीकृते सति तत्र केनचित् अन्येन प्रयोजनेन भाव्यं तत् अन्यत् प्रयोजनमपि नास्ति। तत्र यदि प्रयोजनान्तरं कल्प्यते तर्हि प्रयोजनान्तरस्यापि लक्ष्यतायाः सिद्धये पुनः प्रयोजनान्तरं कल्पनीयम्। पुनः तस्यापि प्रयोजनान्तरस्य लक्ष्यतायाः सिद्धये प्रयोजनान्तरं कल्पनीयम्। एवं रीत्या तत्र प्रयोजनकल्पनायाः समाप्तिः न भवति, अनवस्था दोषः भवति। अतः प्रकृता प्रतीतिकृत अनवस्था दोषः तत्र जायते इति प्रतिपादितम्। पुनः लक्षणावादी वक्तुं शक्नोति यत् लक्षणा शैत्यपावनत्वादि धर्म विशिष्टे एव तटे स्वीकरणीया। गंगायां घोषः इत्यत्र गंगापदं वक्त्रा शैत्यपावनत्वादि विशिष्ट तटबोधनाय लक्षणया शब्दः प्रयुक्तः। अतः अत्र लक्षणा विषयता एव पावनत्वादि धर्मस्यापि भवति। अतः पावनत्वादि रूपः धर्मः लक्षणायाः एव विषयः संपद्यते।
तस्य बोधनाय व्यञ्जनाव्यापारः न कल्पनीयः। पावनत्वादि धर्मयुक्तम् एव तटं लक्ष्यते, लक्षणया उपस्थाप्यते इति सिद्धान्तः स्वीकरणीयः। तर्हि पुनः शंका भवेत् यत् लक्षणायाः अत्र प्रयोजनं किं भविष्यति। तर्हि उच्यते यदा यभिधया उच्यते गंगायास्तटे घोषः, तो गंगायास्तटे घोषः इति यदा उच्यते तदा तटे गंगा संबंध मात्रस्य प्रतीति भवति। तट शब्देन यभिधया तट रूपार्थः उपस्थापितः भवति। अत्र तटनिष्ठ यभिधायाः विषयः केवलः तटः भवति, तटत्व विशिष्टः तटः भवति। किंतु यदा लक्षणया गंगा शब्देन तटः उपस्थाप्यते तर्हि तत्र लक्षणायाः विषयः पावनत्वादि धर्म विशिष्टः तटः भवति। तो लक्षणया पावनत्वादि धर्म विशिष्टस्य तटस्य प्रतीतिः भवति। यभिधया तु तटमात्रस्य प्रतीति भवति। तट शब्दनिष्ठया यभिधया तटमात्रस्यैव प्रतीति भवति। एवं लक्षणया अधिकस्य अर्थस्य प्रतीतिः लक्षणायाः तस्याः प्रयोजनम् अस्ति। यदा तटमात्रः उपस्थापनीयः, तटमात्रम् उपस्थापनीयं भवति, तदा तु तट शब्दस्य प्रयोगः कि तटे घोषः, गंगायाः तटे घोषः इति प्रयोगः भविष्यति। एतेन ज्ञास्यते यत् घोषाधिकरणता तटे वर्तते। किंतु यदि लक्षणया तटः उपस्थाप्यते तदा बोधः भविष्यति घोषाधिकरणता पावनत्वादि धर्म विशिष्टे तटे अस्ति। एवं लक्षणया तटमात्रस्य अत्र उपस्थितिः न भवति, अपितु पावनत्वादि धर्मस्यापि उपस्थितिः भवति तत्र। अतः अधिकस्य अर्थस्य प्रतीतिः लक्षणायाः प्रयोजनं वर्तते। अतः लक्षणायाः विषय एव विषयता शैत्यपावनत्वादौ आगच्छति। अतः शैत्यपावनत्वादेः बोधनाय व्यञ्जनारूपः अन्यः व्यापारः न कल्पनीयः। तदेव काव्यप्रकाशे उच्यते ननु पावनत्वादि धर्मयुक्तमेव तटं लक्ष्यते। पावनत्वादि धर्म विशिष्टम एव तटं लक्षणया उपस्थाप्यते। गंगायास्तटे घोषः इत्यतः अधिकस्य अर्थस्य पावनत्वादि धर्मरूपस्य तटात् यधिकस्य अर्थस्य प्रतीतिश्च प्रयोजनं वर्तते इति विशिष्टे लक्षणा स्वीकरणीया। पावनत्वादि धर्म विशिष्टे तटे लक्षणा स्वीकरणीया। तत् किं व्यञ्जनया इति शंका भवति। इति पूर्वपक्षः भवति कि विशिष्टे लक्षणा स्वीकारे
पावनत्वादि बोधाय व्यञ्जनायाः स्वीकारस्य आवश्यकता न वर्तते। तर्हि इति याः, तो इति यदा पूर्वपक्षः जातः तस्मात् पूर्वपक्षस्य निराकरणाय ग्रंथकृत आह, ग्रंथकारः मम्मटः कथयति, प्रयोजनेन सहितं लक्षणीयं न युज्यते। प्रयोजनेन सहितं लक्षणीयं लक्ष्यं तटं लक्षणया उपस्थापयितुं न शक्यते इति तात्पर्यम् अस्ति। तत्र किं कारणं वर्तते यत् प्रयोजन विशिष्टं लक्ष्यं कथं न लक्षणायाः विषयत्वेन स्वीकर्तुं शक्यते इति। एतस्य कारणम् अग्रिमेन ग्रंथेन प्रतिपाद्यते। ज्ञानस्य विषयो ह्यन्यः फलमन्यदुदाहृतम् इति हेतुरूपेण एतत् सूत्रम् अत्र उपन्यस्तम्। अत्र पूर्वम् अस्य सूत्रस्य अर्थः ज्ञातव्यः। ज्ञानस्य विषयः अन्यः भवति एवं ज्ञानस्य फलमपि अन्यत् भवति। अत्र यथा श्रुतं सूत्रं यदि गृह्यते तर्हि अनेन प्रतीयते यत् विषयफलयोः एव भेदः अत्र प्रतिपाद्यते। ज्ञानस्य यः विषयः भवति, यथा अयं घटः इति ज्ञानं जातं, मन्ये प्रत्यक्षात्मकं ज्ञानं जातं, तस्य ज्ञानस्य विषयः वर्तते घटः। एवं एतद् ज्ञानात् अनन्तरं तस्य ज्ञानस्य फलं भवति। तत्फलं प्रकटता वर्तते अथवा संवित्तिः वर्तते इति तु अन्यत्। अतः प्रतीयते यत् विषय प्रतियोगिकः भेदः फले वर्तते एवं फल प्रतियोगिकः भेदः विषये वर्तते। अर्थात फलाद् भिन्नः विषयः वर्तते एवं विषयात् भिन्नं फलं भवति। तो विषय फलयोः एव भेदः वर्तते ज्ञानस्य इति अर्थः प्रतीयते। किंतु तथा अर्थः अत्र न गृहीतः। अत्र ज्ञानात् इति पदम् अध्याहार्यम्। तेन प्रतीयते यत् ज्ञानात् भेदः वर्तते विषये। ज्ञानात् ज्ञानस्य विषये भेदः वर्तते। ज्ञान प्रतियोगिकः भेदः विषये भवति
एवं ज्ञान प्रतियोगिकः भेदः फलेपि भवति। ज्ञानस्य विषयः ज्ञानात् भिन्नः भवति एवं ज्ञानस्य फलं ज्ञानात् भिन्नं भवति। अयम् अर्थः सिद्धांत रूपेण टीकाकारैः स्वीकृतः अस्ति। विषयः यः भवति घटादिः स ज्ञानस्य कारणं भवति। ज्ञानं तु तत् कार्यं भवति। अतः कारणत्वेन घटादिरूपः विषयः ज्ञानात् भिन्नः भवति। एवं ज्ञानस्य यत् फलं भवति तत् फलमपि ज्ञानात् भिन्नं भवति। यतो हि फलं ज्ञानात् जन्यं भवति, ज्ञानस्य कार्यं भवति। अतः फलं कार्यत्वेन स्वकारणात् ज्ञानात् भिन्नं भवति। एवं ज्ञानस्य भेदः कारणत्वेन विषयेऽपि भवति एवं कार्यत्वेन फलेपि भवति। तर्हि सूत्रस्य अर्थः जातः यत् ज्ञानस्य विषये ज्ञानात् भेदः भवति एवं ज्ञानस्य फलेपि ज्ञानात् भेदः वर्तते। तत् कारणं पूर्वं भवति। अयं घटः इति यदा ज्ञानं भवति तत् ज्ञानस्य कारणं घटः ज्ञानात् पूर्वं तत्र भवति, पूर्वं तस्य सत्ता भवति। अतः ज्ञानपूर्ववर्ती भवति घटः। एवं ज्ञानस्य फलं यद् भवति तत् फलं ज्ञानात् पश्चात् भवति एवं ज्ञान पश्चात् वर्तित्वं फले भवति। इत्थं विषयस्य माने कारणस्य कार्यस्य च योगपद्यं कदाचित् न भवति। एकस्मिन् एव समये कारणस्य कार्यस्य च उत्पत्तिः न भवति। तो पूर्ववर्तित्वेन विषयः कारणत्वेन विषयः ज्ञानात् भिन्नः भवति एवं पश्चाद्वर्तित्वेन कार्यत्वेन फलं ज्ञानात् भिन्नं भवति इति सूत्रार्थः प्रतीयते। अत्र ज्ञानस्य विषयः कः इति तु प्रसिद्धं वर्तते। अयं घटः इति यत् ज्ञानं भवति तर्हि तस्य ज्ञानस्य विषयः घटः भवति इति तु प्रसिद्धं वर्तते। किन्तु ज्ञानस्य फलं किं भवति इति विचारणीयं भवति। अत्र मतैक्यं नास्ति। तत्र फलं किम् एतद् विषये मम्मटेन लिख्यते। प्रत्यक्षादेर् नीलादिर्विषयः फलं तु प्रकटता संवित्तिर्वा इति। नीलः घटः इत्यादि वर्तते।
तत्र नीलः अयं नीलः वर्तते, नीलादिः प्रत्यक्षादि ज्ञानस्य विषयः भवति इति प्रसिद्धम् अस्ति। तु किन्तु अर्थात ज्ञानस्य विषये मतभेदः नास्ति, किन्तु फले मतभेदः वर्तते। तत्र प्रकटता ज्ञानस्य फलं भवति इति भट्टमीमांसकाः स्वीकुर्वते। तेषां मतं वर्तते यत् घटप्रत्यक्षानन्तरं पुनः तेन प्रत्यक्षात्मकेन ज्ञानेन घटे प्रकटता नामकः ज्ञातता नामकः ज्ञेयता नामकः वेद्यता नामकः वा कश्चन धर्मः जन्यते। यावत् देवदत्तेन घटविशेषः ज्ञातः न भवति तावत् तस्मिन् घटविशेषे देवदत्तज्ञानजन्या ज्ञातता न भवति। किंतु यदा देवदत्तः घटं जानाति, चक्षुषा पश्यति, तर्हि देवदत्ते यत् ज्ञानं जातम् अयं घटः इति ज्ञानं तेन घटेन तस्मिन् घटे तेन ज्ञानेन अयं घटः इति देवदत्तनिष्ठ ज्ञानेन तस्मिन् घटे विषये ज्ञातता नामकः कश्चन धर्मः उत्पाद्यते। अतएव पश्चात् भवति मया घटो ज्ञातः इति। ज्ञातता धर्म विशिष्टः घटः अस्य पश्चाद्वर्ती ज्ञानस्य विषयः भवति। पूर्वम् अयं घटः इति यद् ज्ञानं वर्तते तत्र ज्ञाने सविकल्पात्मके ज्ञाने घटत्वं घटश्च भासते। घटत्व विशिष्टः तत्र घटः भासते, विषयः भवति। किंतु पश्चात् यदा ज्ञानं भवति घटो मया ज्ञातः, अत्र ज्ञाने ज्ञातता धर्मः अपि घटे प्रविष्टः। कि ज्ञातता धर्म विशिष्टः घटत्व विशिष्टः घटः ज्ञान विषयी क्रियते। अतः अयं घटः इति ज्ञानात् मया घटो ज्ञातः इति ज्ञानं भिन्नं भवति। यद्यपि घटः घटत्वं च समानं भवति, किंतु पश्चाद्वर्तिनि ज्ञाने ज्ञातता धर्मोऽपि तत्र भाषते। तो भट्टमीमांसकाः स्वीकुर्वन्ति यत् ज्ञानेन ज्ञातता नामकः धर्मः जन्यते विषये। तो अयं ज्ञातता नामकः प्रकटता नामकः यः धर्मः वर्तते स धर्मः ज्ञेयनिष्ठः भवति, ज्ञेयघटादिनिष्ठः भवति। अयमेव ज्ञातता धर्मः प्रकटता धर्मः तंत्रालोके अभिनवगुप्तेन महता प्रबंधेन
विचारितः तत्र प्रतिपादितं यत् वेद्यता या वर्तते सा वेद्यता प्रमेयधर्मः अस्ति। सा वेद्यता ज्ञातता वा अर्थक्रियाकारिणी भवति, प्रयोजनसाधिनी भवति। तत्र अनेकानि उदाहरणानि दत्तानि वर्तन्ते तत्र तन्त्रालोके। यथा यस्मिन् पुरुषे अनेक जन वेद्यता भवति स पुरुषः लोकोत्तरः भवति। तो अनेक जन वेद्यता यत्र भवति स एव पुरुषः नायक रूपेण काव्ये स्वीक्रियते। यथा रामादयः एवं महापुरुषाः अनेके सन्ति, ते लोकोत्तराः संपद्यन्ते। अनेक जन वेद्यता प्रमातृ ज्ञानात् प्रमेये कश्चन भेदः उत्पद्यते। कश्चित् यदि पुरुषः केनचित् योगिना ज्ञातः भवति तर्हि योगी ज्ञान ज्ञातता भवति, तर्हि तस्मिन् पुरुषे लोकोत्तरता शक्तिमत्ता पूर्वतः परिवर्तनं किंचिदपि तत्र परिलक्ष्यते। यदि केनचित् पापिना दृष्टः भवति, ज्ञातः भवति, तत्र अपकर्षः, पुण्यात्मना दृष्टः भवति तो पुण्यात्मज्ञान जन्या ज्ञातता तत्र जायते, अतः तस्य उत्कर्षः भवति। एकम् उदाहरणं दत्तं तत्र वर्तते यत् गृहे कश्चित् या किंचित वस्तु वर्तते, अमूल्यं वस्तु, मन्ये स्वर्णघटः अस्ति, और तत्र सेवकः तं स्वर्णघटं चोरयितुम् इच्छति, किंतु यदा पश्चात् जानाति अयं स्वर्णघटः स्वामिना ज्ञातः अस्ति, तर्हि स्वामिनः ज्ञाततायाः परामर्शात् स्वर्णघट चौर्यकरणे सेवकः तत्र न प्रवर्तते। एवं नायकस्य यत् अंगम नायिकायाः कटाक्षेण दृष्टं भवति, तो यस्मिन् अंगे नायिका ज्ञान ज्ञातता भवति तत् अंगम नायकः कामुकः आनन्दस्यन्दी आह्लादजनकं सुधासागरं च मन्यते। अतः ज्ञातता अर्थक्रियाकारिणी भवति। ईसा ज्ञातता अर्थगता ज्ञेयगता भवति। तो ज्ञेयधर्मः वर्तते प्रकटता इति भट्टानां मतं वर्तते, भट्टमीमांसकानां मतं वर्तते। तर्हि अत्र सूत्रार्थः एवं योजयितुं शक्यते यत् अयं घटः इति ज्ञानं जातं, तस्मात् ज्ञानात् तस्य विषयः यः घटः स भिन्नः भवति, यतो हि विषयः तस्य कारणं वर्तते। एवं अयं घटः इति यत् ज्ञानं वर्तते, तस्मात् ज्ञानात्
जन्याजा घटनिष्ठा ज्ञातता अस्ति प्रकटता नामकः यः धर्मः अस्ति सोऽपि भिन्नः वर्तते। अयं घटः इति ज्ञानात् घटः भिन्नः अस्ति जनकत्वेन कारणत्वेन। एवं घटनिष्ठा या ज्ञातता वर्तते सा अयं घटः इति ज्ञानात् भिन्ना भवति जन्यत्वेन, यतो हि ज्ञानजन्या तत्र भवति ज्ञातता वेद्यता वा। अतः प्रकटता फलं ज्ञानस्य वर्तते। ज्ञेयधर्मः प्रमेयधर्मः अयं वर्तते। एवं प्रमातृज्ञानभेदात् प्रमातृभेदात् तद्ज्ञानभेदात् ज्ञाततापि भिन्नाः भवन्ति। एकस्मिन्नेव पदार्थे अनेकाः ज्ञातताः भवितुम् अर्हन्ति। यावन्तः प्रमातारः तत्र ज्ञातारः भविष्यन्ति। किन्तु प्रभाकरस्य मीमांसकस्य मतं वर्तते संवित्तिः ज्ञानम् एव ज्ञानस्य फलं भवति। अयं घटः इति पूर्वं ज्ञानं भवति, तदनन्तरम् अपरं ज्ञानं भवति अहं घटं जानामि इति। तो अहं घटं जानामि इति यत् पूर्वज्ञानजन्यं ज्ञानं तदेव ज्ञानम् अत्र संवित्ति शब्देन उक्तम्। एषा संवित्तिः ज्ञातृनिष्ठा भवति। यदा देवदत्तः घटं साक्षात् करोति, अयं घटः इति ज्ञानं यदा देवदत्ते जायते, तदा तदनन्तरम् अयं घटः इति ज्ञानेन तस्मिन्नेव देवदत्ते अहं घटं जानामि इति अन्यत् ज्ञानं जन्यते। तदेव ज्ञानं संवित्तिः अस्ति। तदेव ज्ञानम् अनुव्यवसायः अपि उच्यते। एवं ज्ञानस्य फलं प्रभाकरमते अनुव्यवसायात्मकं स्वीक्रियते। यत् फलं ज्ञातृधर्मः अस्ति। एवं प्रकटता ज्ञेयधर्मः संवित्तिस्तु ज्ञातृधर्मः भवति। किन्तु साम्यं वर्तते। अयं घटः इति ज्ञानं यदस्ति तद् ज्ञानं स्वविषयात् घटात् भिन्नं वर्तते इति तु अस्पष्टम्। तथैव अहं घटं जानामि इत्याकारकं यत् ज्ञानं वर्तते तद् ज्ञानम् अपि ज्ञानात् भिन्नं भवति। तद् ज्ञानात् भिन्नम् अनुव्यवसायात्मकं यत् ज्ञानं वर्तते तदेव पूर्ववर्ती ज्ञानस्य फलम् उच्यते। ज्ञानजन्यत्वात् तत् फलम् उच्यते। अतः ज्ञानस्य फलं प्रकटता भवतु अथवा संवित्तिः भवतु, उभयत्र ज्ञानात् फलस्य भिन्नता भवति। यथा ज्ञानस्य विषयात् भिन्नता वर्तते, तथैव ज्ञानस्य फलादपि भिन्नता भवति। अथवा ज्ञानस्य भेदः
यथा विषये भवति तथैव फलेपि भवति इति अर्थः अस्ति। ज्ञानस्य विषयो ह्यन्यः फलमन्यत् उदाहृतम् इति। एतत् सूत्रमादाय अनेके विचाराः बालबोधिनी प्रभृतिषु टीकासु कृताः, किन्तु तस्य तासां टीकानां सारमात्रम् अत्र उपस्थापितं वर्तते। तर्हि केचन वदन्ति संवित्तिः नैयायिकानां मतं वर्तते, तो अनुव्यवसायात्मकं ज्ञानं भवतु नाम तर्कभाषादौ तथा प्रतिपादितं वर्तते। एवं प्रकटता ज्ञातता स्वीक्रियते, प्रकटतां विना घटस्य विषयता ज्ञान विषयता न सिद्ध्येत इति अन्या वार्ता दार्शनिकी वार्ता अस्ति। प्रकृते तु एतदेव ज्ञातव्यं यत् ज्ञानस्य विषयः ज्ञानात् भिन्नः भवति, ज्ञानस्य फलमपि ज्ञानात् भिन्नं भवति। तर्हि अनेन किं सिद्धं कि ज्ञानफलयोः यथा योगपद्यं न संभवति तथैव ज्ञानस्य यः विषयः एवं ज्ञानस्य यत् फलं तयोः ज्ञान विषय फलयोः योगपद्यं यथा न भवति तथैव लक्षणायाः यः विषयः वर्तते एवं लक्षणायाः यत् फलं वर्तते तयोः योगपद्यं न संभवति, युगपद्बोधः न भवति। यदि लक्षणायाः विषयः शैत्यपावनत्वादि विशिष्टं तटं स्वीक्रियते तर्हि स तु विषयः लक्षणायाः जातः। तर्हि फलेन अन्येन केनचित् भाव्यं शैत्यपावनत्वादिषु लक्षणायाः फलत्वस्य यः व्यवहारः प्रयोजनत्वस्य यः व्यवहारः स न संगच्छते। अतः शैत्यपावनत्वादि विशिष्टे तस्ते लक्षणा न स्वीकर्तुं शक्यते। यथा ज्ञानस्य विषयः अन्यः भवति ज्ञानस्य फलम् अन्यत् भवति तथा लक्षणायापि विषयेन अन्येन भाव्यम् एवं लक्षणायाः फलेनापि अन्येन भाव्यम्। अतः अत्र लक्षणा विषय कुक्षौ प्रविष्टं यत् भवति शैत्यपावनत्वादि तत्र फलत्व व्यवहारः यः वर्तते ससंगतः न भवति। अतः एवं स्वीकरणीयं कि लक्षणायाः विषयः तत्र तटः स्वीकरणीयः एवं तटे ज्ञाते सति तत्र पश्चात् व्यञ्जनया शैत्यपावनत्वादेः बोधः भवति व्यञ्जनया एवं विषय फलयोः योगपद्यं तथा निराकृतं भवति। तो शैत्यपावनत्वादौ फलत्व व्यवहार सिद्धये शैत्यपावनत्वादेः बोधः पश्चादेव स्वीकरणीयः, पूर्वं लक्षणायाः विषयः स्वीकरणीयः। लक्षणा वर्तते व्यापारः। व्यापारः यः भवति तस्य स्वरूपस्य प्रतिलम्भः विषयद्वारा एव भवति। विषयं विना व्यापारस्य निरूपणं न कर्तुं शक्यते।
यथा अभिधा व्यापारः कः तर्हि उच्यते संकेतितार्थ विषयः या अथवा संकेतितार्थ विषयकः व्यापारः शब्दस्य अभिधा। तथैव लक्षणा या विषयः कः तर्हि एतावदेव वक्तुं शक्यते शक्य संबद्धार्थ विषयकः व्यापारः। शक्य संबद्धम अर्थम यः उपस्थापयति स व्यापारः लक्षणा। तर्हि लक्षणायाः विषयः पूर्वं तटः स्वीकरणीयः, तदनन्तरं व्यञ्जनया सत्यपावनत्वादेः प्रत्ययः स्वीकरणीयः, व्यञ्जनया ज्ञानं स्वीकरणीयं। तथा सति लक्षणायाः विषयः तटः अन्यः भवति, एवं सत्यपावनत्वादि रूपं फलं च प्रयोजनं च अन्यत् भवति। विषय प्रयोजनयोः योगपद्यं न संभवति, अतः विशिष्टे लक्षणा न स्वीकरणीया। एतत् तात्पर्यं वर्तते ज्ञानस्य विषयो ह्यन्यः फलमन्यत् उदाहृतम् इति कथनस्य इदं तात्पर्यम् अस्ति। केचित् अन्ये विशिष्टे लक्षणां प्रकारान्तरेण निवारयन्ति कि अन्वयानुपपत्ति प्रसूता लक्षणा भवति। अतः यावता अर्थेन अन्वयः उपपन्नः स्यात् तावतः एव अर्थस्य उपस्थापकता लक्षणायां कल्पनीया भवति। तो गंगायां घोषः इत्यत्र घोषाधिकरणत्वस्य अनुपपत्त्या प्रसूता यत्र लक्षणा केवलं तटमात्रम् एव उपस्थापयितुम् अर्हति, न तु पावनत्वादि धर्म विशिष्टं तटम्। यतो हि पावनत्वादि धर्म विशिष्टः यः तटः अस्ति तत्रापि मुख्यार्थ बाधः एव अन्वयानुपपत्तिः एव भवति। यतो हि प्रत्यक्षादि प्रमाणेन पावनत्वादि धर्मः तटे न गोचरीकृतः वर्तते। अतः लक्षणायां कृतायामपि मुख्यार्थबाधः तथैव स्थितः भवति। तो भक्षितेऽपि लशुने न शान्तो व्याधिः इति नियमेन शैत्यपावनत्व विशिष्टे तटे घोषः अत्रापि बाधः वर्तते अंशतः। पावनत्वादि रूपम् अंशम् आदाय तटे घोषाधिकरणत्वं बाधितं भवति। अतः एतदेव स्वीकरणीयं यत् अन्वयानुपपत्त्या तात्पर्यानुपपत्त्या वा या प्रसूता स्वीकृता वर्तते लक्षणा, तया लक्षणया तावानेव अर्थ उपस्थाप्यते यावता अन्वयः संगतः स्यात्। अतः तटमात्रस्य उपस्थितिः गंगापदेन लक्षणया क्रियते इति स्वीकरणीयम्। तर्हि गंगा तटे घोषः इति शाब्दबोधे लाक्षणिके शाब्दबोधे निष्पन्ने पश्चात् वक्त्रा लक्षणया कथं गंगापदेन तटः प्रत्यायितः इति यदा जिज्ञासा भवति तदा तत्र पावनत्वादिधर्माणां प्रयोजनत्वेन कल्पना भवति। अर्थात् एष वक्ता गंगा तटे पावनत्वादिधर्मान् बोधयितुम् इच्छति, पावनत्वादीन् विवक्षति।
इति। अतः पावनत्वादि धर्म विशिष्टे लक्षणा न स्वीकरणीया इति अन्यदपि मतं वर्तते, किन्तु मम्मटेन तु अत्र प्रतिपादितं यत् लक्षणायाः विषयत्वमेव यदि सत्यपावनत्वादि स्यात् तर्हि तत्र प्रयोजनत्वव्यवहारः न संगच्छते। विषयः अन्यः भवति, फलम् अन्यत् भवति। विषयफलयोः योगपद्यं क्वचिदपि न लक्षितम्। अतः लक्षणायाः विषयः केवलः तटः, तदनन्तरं व्यञ्जनया एव तटे शैवित्यपावनत्वादि रूपस्य प्रयोजनस्य उपस्थितिः कल्पनीया इति। अतएव अग्रिमं सूत्रं वर्तते विशिष्टे लक्षणानैवम्। अनेन प्रकारेण विशिष्टे शैत्यपावनत्वादि विशिष्टे तटे गंगापदस्य लक्षणा कर्तुं न शक्यते। व्याख्यातम् एतत्तु पूर्वमेव व्याख्यातं वर्तते। इत्थम् अग्रे ग्रन्थः अस्ति विशेषाः स्युस्तु लक्षिते। तत्र तटादौ ये विशेषाः धर्माः प्रतीयन्ते, ये विशेषाः धर्माः पावनत्वादयः, ते धर्माः अभिधा तात्पर्यलक्षणाभ्यः व्यापारान्तरेण गम्याः सन्ति, उपस्थाप्याः बोध्याः वा सन्ति। तटादौ ये विशेषाः विशेषधर्माः पावनत्वादयः सन्ति, ते न अभिधया बोधयितुं शक्यन्ते, न लक्षणया बोधयितुं शक्यन्ते इति तु पूर्वं प्रतिपादितम्। किन्तु अत्र वृत्तौ कथयति तात्पर्येणापि, तात्पर्यनामिकापि वाक्यनिष्ठा वृत्तिः स्वीकृता वर्तते। तर्हि तात्पर्येणापि शैत्यपावनत्वादयः बोधयितुं न शक्यन्ते। यतो हि तात्पर्यवृत्तिः उपस्थित पदार्थान्वय बोधने एव क्षीणा भवति। अतः संकेतितः अर्थः यः उपस्थितः भवति, तस्य संकेतितस्य अर्थस्य अथवा संकेतितयोः द्वयोः अर्थयोः उपस्थितयोः अर्थयोः अन्वयः तात्पर्यवृत्त्या भवति इति स्वीक्रियते। एवं अन्वयमात्र बोधने परिक्षीणाया वर्तते तात्पर्यवृत्तिः, सा तात्पर्यवृत्तिः पावनत्वाति धर्मबोधने क्षमा नास्ति। अत्र विवृत्तौ तात्पर्यमपि न्यस्तम्। अतः यभिधा तात्पर्यलक्षणाभ्यः व्यापारान्तरेण गम्याः सन्ति ते पावनत्वादयः धर्माः। तच्च व्यापारान्तरं, तत् व्यापारान्तरं किमस्ति? तो यस्य अनेकानि नामानि सन्ति, यथा व्यञ्जनं, ध्वननं, द्योतनं, ते इत्यादयः आदि शब्देन गमनादयः शब्दाः। तो व्यञ्जन ध्वनन द्योतनादयः ये शब्दाः सन्ति, तैः शब्दैः वाच्यं, तैः शब्दैः व्यपदेश्यं बोध्यं व्यवहरणीयम् अन्यद् व्यापारान्तरम् अभिधा लक्षणा तात्पर्य लक्षणाभ्यः व्यापारान्तरं भिन्नः व्यापारः अवश्यमेव ईशितव्यः स्वीकर्तव्यः इति ग्रन्थतात्पर्यं वर्तते। अतएव साहित्यदर्पणे
व्यंजना लक्षण प्रसंगे उक्तम अस्ति वीरता स्वभिधाद्यासु ययार्थो बोध्यते परः सा वृत्तिर्व्यंजनानाम शब्दस्यार्थादिकस्य च तत्र वीरतासु अभिधाद्यासु इत्यत्र सप्तम्याः बहुवचनं प्रयुक्तं वर्तते। अन्यथा यदि अभिधा लक्षणे एव वीरते स्याताम् इति विवक्षितं स्यात् तर्हि बहुवचनं न संगच्छते। अतः तात्पर्यमपि तत्र अस्ति। तो ये तात्पर्यनामिकां वाक्यनिष्ठां वृत्तिं स्वीकुर्वन्ति तेषां मतेपि तात्पर्यनामिका या वृत्तिः वर्तते सा वृत्तिः केवलम् अन्वयं बोधयति, अन्वयमात्रस्य बोधने क्षीणा भवति। एवं काव्य प्रकाशे लक्षणा प्रकरणं समाप्तं भवति। इत्थं वाचकः शब्दः तस्य अभिधानामिका शक्तिः तदर्थः संकेतितार्थः प्रतिपादितः। एवं लाक्षणिकः शब्दः लक्षणानामिका वृत्तिः लक्ष्यः तदर्थश्च। इत्थं संकेतितार्थ बोधकः शब्दः वाचकः शक्य संबद्धार्थ बोधकः शब्दः लक्षकः इति वाचक शब्दस्य लक्षक शब्दस्य च स्वरूपं निर्धारितं भवति। इतः अग्रे काव्य प्रकाशे व्यंजनायाः प्रसंगः वर्तते। तत्र लक्षणा पूर्वं निरूपिता। अतः व्यंजना यत् भवति या भवति सा द्विधा भवति लक्षणामूला अभिधामूला च। तत्र लक्षणामूलं व्यंजकत्वं गंगायां घोषः इत्यत्र प्रदर्शितम्। एवं च मुखं विकसितस्तनम् इत्यादि पद्येपि लक्षणामूलम् एव व्यंजकत्वं निरूपितं वर्तते। तत्र व्यंजनायाः उल्लासस्य कारणं भवति लक्षणा। एकपदोपस्थाप्यत्वं यत्र भवति तत्र व्यंजनायाः समुल्लासः आलंकारिकैः स्वीकृतः वर्तते। तत्र गंगापदेनैव प्रवाह विशेष रूपः उपस्थापितः भवति। एवं गंगापदेनैव तटरूपः अर्थः अपि प्रकाशितः उपस्थापितः भवति। अतः एक शब्दोपस्थाप्यत्वात् तत्र तटे प्रवाहनिष्ठ धर्मः प्रतीयते, अभेदः प्रतीयते द्वयोः अर्थयोः। एक पदोपस्थाप्यत्वं ययोः अर्थयोः भवति तयोः अभेदः प्रतीयते। तो अभेद प्रतिपत्त्या तद्गतः धर्मः तत्र प्रतीयते। अतः गंगात्वेन तटस्य बोधः पावनत्वादिना तटस्य बोधः तत्र व्यंजनया स्वीक्रियते। तत्र मूले वर्तते लक्षणा। अतः लक्षणा मूलं व्यंजकत्वम् अत्र उक्तं। किन्तु यत्र अभिधा एव मूलं भवति अभिधा नन्तरम् एव व्यंजना प्रवर्तते सा व्यंजना
यभिधा मूला उच्यते तद्व्यंजनम तद्व्यंजकत्वं वा यभिधा मूलं भवति। गंगायां घोष इत्यत्र तो पूर्वम अभिधा आयाता, तदनंतरम लक्षणा, तो लक्षणानंतरम प्रयोजन बोधनाय व्यंजना तत्र आयाता। अतः तत्र व्यंजनाया लक्षणामूलत्वम्, अन्यत्र तु यत्र न मुख्यार्थबाधा दिः भवति तत्र तु यभिधा मूलत्वं व्यंजनस्य भवति। तदेव उच्यते एवं लक्षणामूलं व्यंजकत्वम् उक्तम् अभिधा मूलं तु आह। तत्र यभिधा मूलं व्यंजकत्वम् अनया कारिकया प्रतिपाद्यते। अनेकार्थस्य शब्दस्य वाचकत्वे नियन्त्रिते संयोगाद्यैरवाच्यार्थ धीकृत व्यापृति रंजनम इति।